व्याख्या मुद्रां कर सरसिजे पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृत विषदैरंशव प्लावयन्माम् आविर्भूयाद्दनकमहिमा मानसे वागधीशः कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डाक्टर् राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः जानन्त्येव यत् महाभाष्यस्य द्वितीयाध्यायस्य चतुर्थपादस्य सूत्राणां व्याख्यानं साम्प्रतं चलति। अद्य आमहितसूत्रस्य व्याख्यानं भविष्यति। आमहितसूत्रम् अतीवप्रसिद्धं वर्तते, तस्य चर्चा तत्र यत्र कुत्रापि यथा एधाञ्चक्रे इत्यादिषु भवत्येव। एतस्य कः अर्थः, कुत्र च एतत् सूत्रं प्रवर्तते, एतस्य विषये चिन्तनमस्ति पूर्वं यत् काशिकाग्रन्थे, तस्य विषये किञ्चित् उच्यते। अर्थः भवति एतस्य आमः परस्य लेयर् लुक् भवति, अत्र लि इति उक्तं वर्तते। अत्र लि इत्यस्य अनुवृत्तिः भवति मन्त्रे घसहवर्णसवृदहात् वृच् क्रि गमि जनेभ्यो लेः, सूत्राण लि इत्यस्य अनुवृत्तिर्भवति। अत्र प्रायः लि इत्यनेन चिलि इत्यस्य ग्रहणं भवति सर्वत्र, किन्तु अत्र लि इति पदेन लिटः ग्रहणं भवति। अत एव अत्र प्रयोगाः दत्ताः सन्ति एतस्य सूत्रस्य, इहाञ्चक्रे ऊहाञ्चक्रे इक्षाञ्चक्रे इति, यथा अत्र इह धातुः भवति, तत्र इह धातोः लिटि सति, इह लिट् इत्यवस्थायाम् अत्र किं भवति, अत्र इह इत्यत्र यत् सूत्रं वर्तते क्रिञ्चानुप्रयुज्यते लिट् तत् काश्चन काचित् ग्रहणम् इत्यनेन अत्र भवति आम् प्रत्ययः, तेन इहां लि इति भवति, अत्रैव लि इति लिट् इत्यस्य, तेन आमः परस्य लेर् लुक् भवति इति सूत्रेण अत्र लुक् सति पूर्वं तु अत्र द्वित्वादिकार्यं जायते इहाम् इत्येव भवति इहाम्, अनन्तरं तत्र आमन्ता लिट् परः तत्र सूत्रमस्ति, तेन सूत्रेण अत्र किं सूत्रं तावत् उच्यते। अत्र सूत्रं वर्तते यत् कथयामि तावत्, तत्सूत्रमस्ति आम् प्रत्ययवत्क्रियोनुप्रयोगस्य, इत्यनेन आमः आम् लिट् इत्यस्य प्रयोगः भवति आम् क्रियोप्यात् न एवं सत् क्रिञ्चानुपयुज्यते लिट् इति सूत्रात् आमत्लाट् कृभ्यस्तनुप्रयुज्यन्ते इति सूत्रेण अत्र इहां क्रि लिट् इत्यस्य अनुप्रयोगः भवति, क्रि इत्यस्य द्वित्वादिकार्ये सति तत्र इहां चक्री ए इति भवति, इयणि सति तत्र इहां चक्र, एवमेव सर्वत्र भवति। पुनः शृण्वन्तु, यथा इह धातुः भवति, इह धातुः अत्र लिट् लकारः परोक्षलिट् सूत्रेण लिटि सति, अत्र आम् भवति
तत्र सूत्रं वर्तते इजादेश गुरुवतो दृच्छः इजादेधातुमृच्छस्तेन ततः आम स्यात् लिट् इजादेश्च अत्र इजादेश गुरुवतो दृच्छः इति सूत्रेण अत्र आम प्रत्ययः भवति आमः इत्यनेन लिट् इत्यस्य लुप् भवति अनन्तरं कृञ्चानुपचारे लिट् इति सूत्रेण आमन्ता लिट् प्राकृतभ्यस्तेन प्रयुज्यन्ते इति सूत्रेण अत्र अत्र लिट् परक्रि इत्यस्य अनुप्रयोगः भवति तेन इहां क्रि लिट् इति जायते अत्र लिटः स्थाने तत्र आत्मेपदः सत्त्वा तत्र आत्मेपदं भवति आम् प्रत्ययप्रयोगस्य इति सूत्रेण आत्मेपदस्य नियमने सति अत्र प्रथमपुरुषैकवचने ताप्रत्ययः लिषितिरुस् इत्यस्य स्थाने एष इति आदेशः इहां क्रि ए इति भवति द्वित्वाधिकार्ये झणि च सति इहां चक्र इति जायते एवं तत्र प्रयोगस्य स्थितिर्वर्तते संक्षेपेण वैशद्येन तु तत्र बहु अत्र विचारः अस्ति अत्र विचार्यते तेन अत्र इहां चक्रे ऊहां चक्रे ईक्षां चक्रे इति रूपाणि अत्र अने काशिकाकारेण दत्तानि एतावानेव विचारः काशिकायां वर्तते अधिकः विचारः नास्ति किन्तु भाष्ये तस्मिन् सूत्रे भूयान् विचारः वर्तते तत्र सः पूर्वमेव भाष्यकारः एतस्य व्याख्यानसमये तत्र वार्तिकम् उपस्थापयति आमो लेर् लोपे लुङ् लोट रूपसङ्ख्यानं चेत् आमः परस्य लेह् लोपः भवति तर्हि तस्य लोपविषये लुङ् इत्यस्यापि सङ्ख्यानं कर्तव्यं लोट् इत्यस्यापि सङ्ख्यानं कर्तव्यम् अर्थात् यथा लिट् इत्यस्य लकारस्य ल इत्यस्य लोपः भवति तथैव लुङ् इत्यत्र यः लकारः वर्तते लोट् इत्यत्र यः लकारः भवति तस्यापि लोपः कर्तव्यः एवं रूपेण अत्र व्याख्यातवान् आमः लेर्लोपे लुङ् लोटौ रूपसङ्ख्यानं कर्तव्यं तत्र प्रयोगमपि दत्तवान् यथा अत्र तं वैजवापयो विदामक्रन् अत्र विदामक्रन् इति वर्तते अत्र विदधातुः भवति तस्मात् अत्र निपात्नात् आं जायते विदाम् अत्र इति कृञ्चानुप्रयुक्ते लिटि सूत्रेण अत्र निपात्नात् क्रि लुङ् इति अनुवर्तते विदाम् क्रि लुङ् इति भवति पूर्वं तत्र अत्र लुङ् लकारः तस्य लुक् भवति आमः इति सूत्रेण लुकि सति अत्र अनन्तरं तत्र क्रि लुङ् इत्यस्य अनुप्रयोगः भवति अनन्तरं तत्र अत्र किं नाम लुङ् लुङ् इत्यस्य बहुत्ववक्षां बहुवचनस्य अत्र झि इति प्रत्ययः झि इत्यस्य झकारस्य अन्तादेशः इकारस्य लोपः ठकारस्य संयोगान्तलोपः अन् इति भवति विदां क्रि अन् इति जायते अत्र लिट् तत्र एवं तत्र अत्र किं भवति अत्र यः तत्र चिली भवति चिलेः अत्र अनेन सूत्रेण लोपः जायते चिलीघटकस्य तत्र लि इत्यस्य तत्र सूत्रमस्ति तस्य मन्त्रे घोषहरणस्य इत्यादि सूत्रेण अत्र लोपः भवति लोपे सति विदा विदा विदां क्रि अन् इत्यवस्थायां यडि सति विदां विदाम् अक्रन् इति रूपं जायते अडागो अत्र जायते एवं रूपेण अत्र लोट् लकारे विदां कुर्वन्ति इति भवति एवमेव एवम् अत्र विचारः सञ्जातः यत्र लि इति लोपे लुङ् इत्यस्यापि ग्रहणं करणीयं लोट् इत्यस्यापि ग्रहणं करणीयं तेन विदाम् अक्रन्ति सिद्ध्यति विदां कुर्वन्ति इति सिद्ध्यति अत्र विदां कुर्वन् भवति किन्तु अत्र तथा अत्र एतस्मिन् विषये भाष्यकारः वार्तिकं व्याचक्षणः इत्थम् आह यत् लुङ् लोटोः उपसङ्ख्यानं कर्तव्यं तां वायुपापयो विदामक्रन् अस्य
भवन्तो विदा कुर्वन्तु एवं तत्र प्रयोगाः दत्ताः। भाष्यकार अत्र पृच्छति तर्हि आमः इति सूत्रे लुङ् लोटोः अपि ग्रहणं करणीयं वा न वा करणीयं, तत्तर्हि वक्तव्यं। भाष्यकारः कथयत् न वक्तव्यं, वस्तुतः अत्र लीग्रहणं निवर्तिष्यते इति कथयति। अत्र लीग्रहणं यद्वर्तते तस्य आवश्यकता नास्ति, निवृत्यते। निपातनादपि अत्र लुक् सिद्ध्यति, निपातनादपि अर्थात् अत्र विदामक्र इत्यत्र विदां कुर्वन्तु इत्यत्र ली इत्यस्य यः लोपः भवति स निपातनादपि सिद्ध्यति। तु सूत्रे तादृशं स्वरूपं प्रयोगस्य दत्तं वर्तते, अतः निपातनादेव सिद्धि स्यात्। तदर्थम् अत्र लुङ् लोटो लोटोः ग्रहणं न करणीयम्, अत्र ली इत्येव तत्र लिटः एव ग्रहणं करणीयम् इति सूच्यते। अतैव अत्र यटः कथयति निपातनादपि अत्र लुक् सिद्ध्यति, तत्त्वनपेक्षायां परिहारः उक्तः। एतस्मिन् विषये तत्र कैयटः नागेशः अपि कथयति यद्यपि पूर्वसूत्रे लेरिति, पूर्वसूत्रे नाम अत्र यत्पूर्वसूत्रम् अत्र जातं वर्तते तत्र तस्मिन् विषये एव चिन्तनं भवति। मन्त्रे घसहरणसवृद्धा द्विज क्रिगमि जनेभ्यो लेह इति सूत्रे अत्र लेह इति पदेन चिलेह ग्रहणं वर्तते, किन्तु अत्र ली इति पदेन लिटः ग्रहणं वर्तते इति कथनस्य आशयः। अतैव अत्र वार्तिक नागेशः कथयति पूर्वसूत्रे लेरिति चिलेर्ग्रहणं, तथापि अत्र योग्यतावशात् लिटः एव ग्रहणम् इति वार्तिकं। योग्यतावशात् अर्थात् अत्र ली इति तत्र चिलेः तत्र योग्यता नास्ति, अतः अत्र लिटः एव योग्यता वर्तते, अतः लिट् एव प्रवर्तते, फलतः अत्र लिटः एव ग्रहणं भवति, न तु ली इति पदेन चिलेर्ग्रहणं भवति। इत्थम् अत्र विचारयति। अग्रे यत् तत्त्वनपेक्ष्य अयम् उपरिहारः उक्तः इति विषये नागेशः कथे लेह इत्यननुवृत्त्य सर्वेष्टसिद्धौ तदनुवृत्तिम् अभ्युपगम्य लुङ् लोटोः निपातनाश्रयणम् अयुक्तम् इत्यपेक्षा बीजम् इति स्वकीयम् अरुचिं कृतवान्। तात्पर्यम् इत्थमस्ति यत्र वस्तुतः ले इति ग्रहणस्यापि तत्र अनुवर्तनस्य आवश्यकता नास्ति, इति भाष्यकारः कथयति ली ग्रहणं निवर्तिष्यते, अर्थात् ली ग्रहणं तत्र न क्रियते, अनुवर्तनं न क्रियते। तेन आमः परः यः कश्चन भवति सर्वस्यापि लुक् भवति, तात्पर्यम् आयाति। तेन आमः परस्य लेर्लोपः लेर्लुक् भवति इति न कथनीयम्, आमः परस्य लुक् भवति। तो आमः परः कोऽपि स्यात्, कोऽपि प्रत्ययः स्यात्, तत्र लिट् भवेत्, लोट् भवेत्, लुक् भवेत् अथवा अन्यः कश्चन स्यात्, सर्वस्यापि लुक् भवति इति एव अत्र तत्त्वनपेक्ष्य अयं परिहारः उक्तः, अर्थात् तस्य आवश्यकता एव नास्ति लि इत्यस्य, अतः लि इत्यस्य अनुवृत्तिर्न भवति इति कथनस्य आशयः। अत्र आक्षेपः भवति यदि निवर्तते प्रत्ययमात्रस्य लुक् प्राप्नोति, अर्थात् यदा लि इति ग्रहणं न क्रियते तो यः कोऽपि प्रत्ययः आमन्तात् परः वर्तते तस्य सर्वस्य प्रत्ययस्य लुक्स् प्राप्नोति। तेन किं स्यात्? तदा उच्यते तर्वादेरपि इत्यर्थः इति कैयटः व्याख्यातवान्, अर्थात् तर्वाद् यत्र विजयते तरां यथा इत्यत्र वर्तते, एवं कुत्रापि तत्र तरत्वम् इत्यादि प्रत्ययानां स्थितिः वर्तते तेषामपि अत्र लोपः स्यात्। अतैव तर्वादेरिति विषये नागेशः व्याख्याति लावस्थायामेव लुकः प्राप्य कृदं तत्पात् प्राप्यकेन तरव उत्पत्स्यते इत्याशयः। कारणम् इत्थं भवति यदा आम् इति प्रत्ययः भवति
इजादेश गुरुमतो निच्छा इति सूत्रेण तदा आम इति प्रत्यय कृत वर्तत। यदा कृत भवत तस्य प्रातिपदिक संज्ञा भवति, तरी प्रातिपदिकं भवति, सुबोत्पत्ति रवि भवति। फलतः अत्र प्रातिपदिकत्वात् अत्र तरप इत्यस्य प्रयोग अत्र प्रयोगः स्यात्। यतो हि विभज्यो पदे तर्वीय सुनौ इति सूत्रेण विभज्योपदे द्विवचने तर्वीय सुनौ अत्र तरप प्रत्ययः स्यात्। एवं तमप प्रत्ययः स्यात्, तस्यापि सर्वस्य अत्र लुक् स्यात्। अतएव अत्र तर्व उत्पस्यते आदिना तमप तदंतात उत्पन्नः आम च ग्राह्यः इति कथनस्य आशयः। अत्र एतस्मिन् विषये भाष्यकारः समादधाति इष्यते एव प्रत्ययमात्रस्य, अर्थात् प्रत्ययमात्रस्य लुक् इष्यते आतश्चेष्यते एवं याः कृञ्चान् पिलिलिटि इति। यदि च प्रत्ययमात्रस्य लुक् भवति तत एतत् उपपन्नं भवति, अर्थात् यदा प्रत्ययमात्रस्य लुक् जायते तदैव कृञ्चान् पिलिलिटि सूत्रेण तत्र लिट् परस्य क्रियः अनुप्रयोगः भवति, माने क्री भू अस् इत्येषां तत्र अनुप्रयोगः भवति क्रमशः। अत एव एतदुपन्नवृथा अनेन सूत्रेण लिट् परस्य क्री धातोः, लिट् परस्य भू धातोः, लिट् परस्य अस्त अस् धातोः तत्र प्रयोगः भविष्यति। एवम् अत्र समाधानं दत्तं तेन इत्थम् आयातं यत् तत्र लीग्रहणस्य आवश्यकता नास्ति, केवलम् आमहित्येव सूत्रं भवति, उल्लुकित्यस्य अनुवृत्तिर्भवति, प्रथामन्तात् परस्य प्रत्ययमात्रस्य लुक् जायते। एवम् अत्र एवं भूतः विचारः अत्र सम्पन्नः। किन्तु कश्चन दोषः अत्रापि आयाति, आमन्तेभ्यो डलः प्रतिषेधः वक्तव्यः, आमन्तेभ्यः डलः प्रतिषेधः वक्तव्यः। कुत्र एवं स्यात्? यथा शम् इति धातुः, तम् इति धातुः, तत्र लिट्लकारः तिप् प्रत्ययः तस्य स्थाने ळल् इति भवति। अत्र द्वित्वाधिकारे सति शं शं शशम् अतुधायति वृद्धौ सत्यां सशां तताम् इति रूपं जायते। अत्रापि आम् इति स्वरूपं जायते, शशाम् इत्यत्रापि आम् इति भवति, तताम् इत्यत्रापि आम् इति रूपं भवति। फलतः ततः परः यः अकारः लण् इत्यस्य तस्यापि लोपः स्यात् अनेन सूत्रेण, आमः इति सूत्रेण। अतः तस्य लोपः न भवेत् इति कृत्वा तस्य प्रतिषेधः वक्तव्यः। वृद्धौ गतायाम् आमः इति लुक् प्राप्नोति इति शङ्का तत्र कृता वर्तते। एतस्य समाधानं भाष्यकारः कथयति, आमन्तेभ्योऽर्थवद्ग्रहणात् णलो अप्रतिषेध, अर्थात् आमः इति सूत्रे अर्थवतः एव आमः ग्रहणम्, न तु अनर्थकस्य, अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम् इति परिभाषा अत्र प्रवर्तते। यत्र इजादेश गुरुमतो निरीक्षा इति सूत्रेण यः आम् प्रत्ययः भवति सः अर्थवान् वर्तते, शशाम् इत्यत्र यः आम् वर्तते सः शशाम् इत्यस्य अङ्गं वर्तते, अवयवः वर्तते। तत्र समुदायस्य अवयवः अर्थवान् न भवति, समुदायः अर्थवान् भवति इति कृत्वा तद्घटकः यः आम् सः अनर्थकः, अर्थात् अर्थवद्ग्रहणे नानर्थकग्रहणम् इति सिद्धान्तात् अत्र शशामघटकस्य आमः ततामघटकस्य आमः आम तत्र ओम् इत्यनेन ग्रहणमेव न स्यात् अनर्थकत्वात्। फलतः ततः परस्य नरः लोपस्य प्रसङ्गः एव नास्ति, तर्हि प्रतिषेधकथनस्य आवश्यकता न वर्तते इति समाधानं तत्र दत्तवान्। लिखति च आमन्तेभ्यः अर्थवद्ग्रहणात् लणलः अप्रतिषेधः, अर्थात् अनर्थकः प्रतिषेधः प्रतिषेधः लुक् कस्मान् न भवति, शशां ततामिति अर्थवद्ग्रहणात् अर्थवतः आम् शब्दस्य ग्रहणं, न च एषः अर्थवान्। यथा अस्माभिः उक्तं समुदायः अर्थवान् भवति, समुदायघटकः एकदेशः अनर्थकः भवति।
अत्र आम प्रत्ययः तत्र स्वार्थे वर्तते, कथम स्वार्थे वर्तते, तत्र कार्यं वर्तते, तत्र परिभाषा अस्ति, अनिर्दिष्टाः प्रत्ययाः स्वार्थे भवन्ति इति कृत्वा आम अर्थवान वर्तते। यद्यपि अत्र शंका कथम स्यात्, आम इति प्रत्ययः कस्मिन् अर्थे भवति इति सूत्रे इजादेश गुणवत्तो निच्छा इति सूत्रे तथा कथनं नास्ति। चेत् आम स्वयमेव अनर्थकः वर्तते, तर्हि अर्थवद्ग्रहणेन अनर्थकस्य ग्रहणम् इति परिभाषा प्रत्ययेव कथं स्यात्। एतस्मिन् विषये उच्यते यद्यपि आम इति प्रत्यय विधान समये कश्चन अर्थविशेषः तत्र निर्दिष्टः नास्ति, तथापि एषा परिभाषा वर्तते अनिर्दिष्टाः अनिर्दिष्टार्थाः प्रत्ययः स्वार्थे भवन्ति, अर्थात् यस्य प्रत्ययस्य अर्थः निर्दिष्टः न वर्तते सः प्रत्ययः प्रकृत्यर्थे एव भवति। स्वार्थं नाम प्रकृत्यर्थः, प्रकृत्यर्थे भवति, अतः प्रकृत्यर्थे सत्वात् अयम् आम् प्रत्ययः अर्थवान् स्वयमेव जायते प्रकृत्यर्थस्य कथनात्। अग्रे अत्र एतस्य समाधानस्य विषये वार्तिककारः कथयति, आमन्तेभ्यो अर्थवत् ग्रहणाल्लोप प्रतिषेधः चेत् अमः प्रतिषेधः। भवान् कथयति यत् आमन्तेभ्यः अर्थवत् ग्रहणं भवति, फलतः अर्थवतः एव आमः ग्रहणं भवति, अनर्थकस्य आमः ग्रहणं न भवति, अतः णलोपस्य प्रतिषेधस्य आवश्यकता न वर्तते। किन्तु अत्र एवं भूतः अपि कश्चन प्रयोगः यत्र आम् अर्थवान् वर्तते। कथं भूतः सः प्रयोगः, कश्च प्रयोगः? तत्र एवमस्ति यत् अमधातुः वर्तते, अमधातुः तत्र गत्यादिषु अर्थेषु वर्तते, तत्र तस्य लिटि लकारे अम लिट् इत्यवस्थायां लिटास्थाने तिप् प्रत्ययस्थाने ळल् इति आदेशः, अम अ इत्यवस्थां द्वित्वाधिकारे सति आम अ इतिवत् अम अम अ अम, अत्र सवर्णदीर्घे आम इति, आम अ इति वर्तते, अत्र अयम आम शब्दः अर्थवान् वर्तते, तथा परशरणः लुक् प्रसङ्गः स्यात् एवम् अत्र उक्तम्। अतः एतस्य समाधानं तदैव भवेत् यदा णलः लु आमन्तेभ्यः णलः प्रतिषेधः कर्तव्यः इति वचनं स्वीकृतं स्यात्। भाष्यकारः कथयति एतस्य वचनस्य आवश्यकता नास्ति, उक्तं वा, एतत् समाधानं पूर्वमेव कथितं वर्तते। प्रश्नः भवति किम् उक्तं, कीदृशं समाधानं पूर्वमुक्तं वर्तते एतस्मिन् विषये। भाष्यकारः कथयति सन्निपातलक्षणविधिर्निमित्तं तद्विघातस्य, सन्निपातलक्षणः विधिः, अत्र यः अत्र दीर्घः सञ्जातः अमित्यत्र तत् णल् इति निमित्तम् आदायैव अतुधा इति सूत्रेण पूर्वम् अत्र दीर्घः भवति, येन अत्र आम इति स्वरूपं जायते। अतः यः णल् आत्मानं निमित्तीकृत्य अत्र दीर्घं विधाय आम इति स्वरूपं दत्तवान् तस्यैव विघाताय अयम आम इति स्वरूप विशिष्टः धातुः तस्य लोप विषये निमित्तः निमित्तरूपेण न प्रवर्तेत। एवं सन्निपातलक्षणः वर्तते, सन्निपातः नाम संबंधः, कः संबंधः? णल् आम इत्यनयोः अत्र निमित्तनैमित्तिक भावसंबंधः, तं संबंधम् आदाय यत्र दीर्घादिकार्यं जातं तेन आम इति स्वरूपं निष्पन्नं, तेन सः आम इति स्वरूपं णलः विघाताय अत्र प्रवृत्तः न स्यात्। अतएव अत्र एतस्मिन् विषये उच्यते उपजीव्यस्य विरोधं न कर्तुं शक्नुयात्, फलतः अत्र न कश्चन दोषः। अतः
हमन्तेभ्यः प्रतिषेधः वक्तव्यः इति यः विचारः पूर्वं वार्तिककारेण दत्तः सः निराकृतः, तस्य आवश्यकता नास्ति। एवम् अयमपि विचारः सम्पन्नः। अग्रे तत्र विचारः आयाति, पुनर्लुगादेशापवादः आहोष्वित् कृतेषु आदेशेषु भवति। अत्र लुग् विषये चिन्तनम्। अयं यः लुक् वर्तते सः आदेशानाम् अपवादः भवति। पूर्वं लुग् भवति, अनन्तरम् आदेशादिकं कार्यं भवति। अत्र आदेशेषु कृतेषु सत्सु अत्र लुक् प्रवर्तते, पक्षद्वयम् अत्र वर्तते। प्रथमः पक्षः वर्तते यत् आदेशान् अपवादत्वेन प्रवाद्य पूर्वं लुग् भवति, अनन्तरं तत्र आदेशाः भवन्ति इति एकः पक्षः। अपरः पक्षः वर्तते आदेशेषु कृतेषु सत्सु तत्र आमः इति लुक् प्रवर्तते। अत्र कतरः पक्षः ज्ञायान् इति विषये प्रश्नः। भाष्यकारः कथयति आदेश अत्र लुग् आदेशापवादः, अयं लुक् यः वर्तते तत्र आदेशापवादः। पूर्वं लुग् भवति, अब तत्र आदेशान् तत्र अवादत्वेन प्रवाद्य पूर्वं लुक् प्रवर्तते, अनन्तरम् आदेशः भवति। लुक् आदेशानाम् अपवादः, एतस्य व्याख्यानं तत्र कैयटः कथयति। कथं लुक् आदेशानाम् अपवादः भवति? तत्र एकं तत्र लौकिकम् उदाहरणं दत्तं वर्तते। सर्वेभ्यो ब्राह्मणेभ्यो दधि दीयतां तक्रं कौण्डिन्याय। तो यद्यपि कौण्डिन्याय दधि दानेपि तक्रदानं भवितुमर्हति, तथापि पृथक्तया तक्रदानस्य कथनात् कौण्डिन्याय दधि दानस्य बाधा भवति। एवमेव अत्रापि, अत्र आमः परस्य प्रत्ययस्य लुक् साधयति यत् तेन ज्ञायते अत्र ये आदेशाः तत्र प्राप्ताः वर्तन्ते ते एतस्मिन् विषये न भवन्ति। इत्थम् अत्र सत्यविसम्भविवादनं तक्रदानेन दधिदानस्य इव अत्रापि आदेशानां बाधा भवति, लुग् एव प्रवर्तते इति। अग्रे तत्र एतस्मिन् विषये पुनः अपि शङ्का भवति, प्रश्नः भवति, जिज्ञासा भवति। तिङ्कृताभावस्तु, तिङ्कृतस्य तु अभावः। तो तिङ्कृतं किं भवति? पूर्वम् इत्थमेव विचारणीयं। भवन्तः जानन्ति यत्र पदसंज्ञाविधायकं सूत्रं वर्तते, सुप्तिगन्तं पदं सुबन्तं तिगन्तं चापदसंज्ञं स्यात्। अत्र यदा लुक् भवति चेत् तर्हि अत्र आमन्तं यत् आमन्तः यः शब्दः वर्तते तस्य पदत्वमेव न स्यात्। तिङ्के स्यात्, तिगन्तमादाय अत्र पदत्वं स्यात्। अत्र पदत्वं कथं स्यात्? भाष्यकारः कथयति सुबन्तं पदं पदसंज्ञा भविष्यति। एवं तत्र तिङ्कृतस्य तु अभावः, कस्य? पदत्वस्य अभावः, पदत्वं न स्यात्। भाष्यकारः कथयति एतत् पदं सुबन्तं वर्तते, सुबन्तत्वात् अत्र पदसंज्ञा भविष्यति। प्रश्नः भवति सुबन्तं कदा भवति सः? यदा सः तस्य प्रातिपदिकसंज्ञा जायेत। एतस्य प्रातिपदिकसंज्ञैव कथं स्यात्? प्रातिपदिकसंज्ञा स्यात्, अनन्तरं सुबुत्पत्ति स्यात्, तदा सुबन्तत्वं भवेत्, तदा पदसंज्ञा स्यात्। अतः अत्र स्वादुत्पत्तिः कथं भवतु अर्हति? एतस्मिन् विषये भाष्यकारः सम्यक् प्रतिपादयति, तथैव वार्तिककारः विवार्तिकं प्रस्तौति। लकारस्य कृत्वात् प्रातिपदिकत्वं तदाश्रयं प्रत्ययविधानम्। अत्र लकारः भवति, अत्र लकारः, सर्वेपि लकाराः ये सन्ति ते सर्वे कृतसंज्ञकाः वर्तन्ते, यतोहि कृदतिङ् इति सूत्रं वर्तते। तिङ् भिन्नाः प्रत्ययाः कृतसंज्ञाः स्युः
तो अत्र लट लिट लुट प्रभृतयः ये लकारः सन्ति सर्वे तिङ्भिन्नाः प्रत्ययः धातोः इत्यधिकारे विहिताश्च इति कृत्वा सर्वेऽपि कृत्संज्ञकाः वर्तन्ते। अतः लकारस्य कृत्वात् अत्र किं स्यात्? प्रातिपदिक संज्ञा स्यात्। तदाश्रयं प्रत्ययविधानं लकारः कृत् वर्तते अतः कृतब्धिसमासात् सूत्रेण तु प्रातिपदिक संज्ञा भविष्यति। तदाश्रयं प्रत्ययविधानमर्थात् तत्र प्रातिपदिक संज्ञाम् आश्रित्य अत्र सुबुत्पत्ति स्यात् सौजस्वमुटिति सूत्रेण। यदा अत्र स्वाद्युत्पत्ति स्यात् तर्हि पदत्वं स्यात्, प्रातिपदिकत्वात् प्रातिपदिकाश्रयत्वात् आस्वाद्युत्पत्तिर्भविष्यति। एतस्मिन् विषये प्रदीपकारः किञ्चित् व्याख्याति। अत्र अतिङ् इति कृतसंज्ञाप्रतिषेधः तिङ् भाविनः लकारस्य, अतिङ् इति कृतसंज्ञाप्रतिषेधः तिङ् भाविनः लकारस्य, तिङ् भाविनः लकारस्य अतिङ् इति कृतसंज्ञाप्रतिषेधः भवति। अयं तु तिङ् भावी न इति न कश्चन दोषः, अर्थात् यस्य लकारस्य स्थाने तत्र तिङ् प्रत्ययाः अग्रे भविष्यन्ति इत्याशा वर्तते तदा तस्य तिङ् भावित्वात् अत्र तेषां तत्र प्रातिपदिकसंज्ञा न भवितुमर्हति, कृत्संज्ञा न भवितुमर्हति, सोरि कृत्संज्ञा न भवितुमर्हति कृतसूत्र। किन्तु अत्र यः लकारः तस्य आमः इत्यनेन यतोहि लुक् भावी वर्तते तस्मात् धेतोः अत्र आम् प्रत्यये सति तस्य लुक् स्यात् इति कृत्वा सः लकारः तिङ् भावी नास्ति इति कृत्वा तस्य अत्र कृतसंज्ञा भवितुमर्हति। कृतसंज्ञायां सत्यां अत्र प्रातिपदिक तत्र प्रातिपदिकत्वं स्यात्, प्रातिपदिकसंज्ञायां सत्यां सूत्पत्ति स्यात्, तदा पदत्वं स्यात्। एतस्मिन् विषये तत्र पुनः अपि कश्चन दोषः उपस्थाप्यते भगवता भाष्यकारेण। सुपश्रवणं प्राप्नोति यथा एधाम् इत्यत्र इहाम् इत्यत्र आम् इत्यस्य अत्र सुपश्रवणं स्यात्, अत्र सुपत्ति स्यात् तर्हि सुपश्रवणं स्यात्। उच्यते सुपश्रवणं न भवितुमर्हति, कथम्? अव्ययादिति लुक् भविष्यति, अव्यादाप् सुप इत्यनेन लुक् स्यात्। प्रश्नः भवति कथम् अव्ययत्वम्, एतस्य अव्ययसंज्ञा कथं भवितुमर्हति मान्त इति समुदायस्य? उच्यते अव्ययत्वं मकारान्तम् आदाय, यदि अत्र एधाम् इति इहाम् इति इक्षाम् इति किं वर्तते? आमन्तशब्दः मकारान्तः वर्तते, अत्र कृण्मेजन्तः इति सूत्रं वर्तते। कृतयो मान्तः एजन्तश्च तदन्तस्य अव्ययसंज्ञा भवति, अतः अत्र एधाम् इत्यस्य अव्ययसंज्ञा स्यात्। अव्ययसंज्ञायां जातायाम् अत्र यः सुप् विहितः वर्तते सौजसवडिसूत्रेण तस्य अव्यादा सुपः इत्यनेन लुग् भवति, फलतः अत्र सुपः श्रवणस्य प्रसङ्गः नास्ति। एवम् अत्र विचारः दत्तः, कृदन्तं मान्तम् अव्ययसंज्ञं भवति इति अव्ययसंज्ञा भविष्यति। क्रेजन् कृण्मेजन्त इति सूत्रेण अत्र कृदन्तस्य विशेषणं तत्र मेजन्तग्रहणं वर्तते, मान्तं मान्तश्च एजन्तश्च, न तु कृतः अत्र विशेषणं वर्तते। तो स्वरादिषु यत् आम् इति पठ्यते तेन तद्धित् प्रकरणात् तद्धित् साचार्यवत् तद्धितः एव गृह्यते इति कथनस्य आशयः। अत्र विचारः भवति भवतु नाम, किन्तु एवं सति अत्र एकः प्रयोगः वर्तते, यत् प्रकारयाञ्चकार अत्र स्वरः कथं स्यात्, स्वरविषये चिन्तनम्। यतोहि अत्र प्रशब्दस्य अनुदात्तत्वम् इष्यते, तच्च तिवादि लुक् सति, यदा तिवादिनाम् अत्र लुक् स्यात् तर्हि अत्र तिङ्चोदात्तवति इति सूत्रेण तत्सिद्ध्यति, अन्यथा न सिद्ध्यति तर्हि एतस्य विषये तत्र चिन्तनं जायते। एतस्मिन् विषये भाष्यकारः समाददाति,
अत्र किञ्च उदात्तवत् इत्यनेन स्वरः नास्ति। स्वरः कृदन्त प्रकृतिस्वरत्वात् अर्थात् कृदन्तम् उत्तरपदं प्रकृतिस्वरं भवति इत्येष स्वरः भविष्यति अर्थात् गतिकारकोपपदात्। तो गतिकारकोपदात् कृत् इति सूत्रं वर्तते। गतिकारकोपपदः गतिकारकोपपदात् यत् वर्तते कृत् तस्य पूर्वपद प्रकृतिस्वरः भवति। पूर्वपद प्रकृतिस्वरे सति अत्र सतिशिष्टस्वरत्वात् प्रघटकः यः अकारः सः अनुदात्तं पदमेकव्रजन्ति सूत्रेण अनुदात्तः भवति, फलतः तत् अनुदात्तता भवितुमर्हति। अत्र पुनः प्रश्नः भवति तथा च निघाता निघातसिद्धिः। तथा च निघाता निघातसिद्धिर्भवति चक्षुष्कामं याजयाञ्चकार। अत्र याजयाञ्चकार इत्यत्र एकं सूत्रं वर्तते तिङ्गतिङ्गः अतिङ्गः परस्य तिङ्गः सर्वानुदात्तता भवति। तो अत्र यदा याजयान् इति यः शब्दः सः सुबन्तः भवति तस्मात् परः यः चकारः सः तिङ्गतिङ्गः इति सूत्रेण सर्वानुदात्तस्य तस्माच्च निघातः सिद्धो भवति। अतः तस्य वारणम् अत्र करणीयं वर्तते। अत्र आमन्तस्य तिङन्तत्वात् तत्र उच्यते अत्र आमन्तः यः वर्तते सोऽपि अत्र तिङन्तः वर्तते। अतः तस्य तिङन्तत्वात् यतोहि पूर्वं तत्र सः तादृशं स्वरूपं तिङन्तत्वात् निघातः न प्रवर्तते आमन्तस्य इत्युच्यते। तस्मात् परं तिङन्तं तु चकारादि निहन्यते। अर्थात् अत्र आमन्तस्य तत्र निघातत्वं न स्यात् यतोहि तत्र आमन्तं यत् स्वरूपं वर्तते तत् अतिगन्तं वर्तते। चकार इति यद् वर्तते तत्र तिङन्तं वर्तते। अतः आमन्तात् परस्य तिङन्तस्य चकार इत्यस्य तत्र सर्वानुदात्तत्व स्यात् याजयाम् इत्यस्य स्यात्। तत्र अतः प्रश्नः यः जातः चक्षुष्काम याजयान् चकार तत्र चक्षुष्काम इति अतिगन्तं पदम् आदाय तस्मात् परस्य याजयाञ्चकार इत्यस्य सर्वानुदात्तता भवेत् इति प्रश्नः। समाधानम् एतस्य सञ्जातं यत्र याजयाञ्चकार इत्यत्र याजयां यत् पदं वर्तते तद् भिन्नं पदं तत्र सुबन्तं तस्मात् परः यः चकार इति वर्तते तस्य सर्वानुदात्तता भवति याजयान्ति सर्वानुदात्तता न भवति इत्यर्थः। अत एव अत्र लिखितं याजयाञ्चकार इत्यतिङ्गतिङ्गः इति तस्य निघातस्य च अनिघातः तस्माच्च निघातस्य तथा तस्मात् परः यः चकार इति भागः तस्य सर्वानुदात्तता भवति इति कथनस्य आशयः। एवं तत्र यदा एवं भूतः शब्दः लिट्लकारस्य यः वर्तते तत्र कश्चन तत्र वर्तते उपसर्गः तेन सह गतिसमासः भवति। एवमेव नय वर्तते नया समासः भवति। तो नया तु समासप्रसङ्गः अत्र नया अत्र समासः स्यात्। यदा अत्र हारयाञ्चकार हारयाञ्चकार इत्यत्र न इति कथ्यते न हारयाञ्चकार अत्र न इति सुबन्तं हार्याम् इति सुबन्तम् अनयोः अत्र समासः स्यात्। तेन नकारयां न हारयां नकारयां न हारयाम् इति स्वरूपम् अत्र स्यात्। अत्र उच्यते नय सुबन्तेन सह समस्यते इति समासः प्राप्नोति इति प्रश्नः। एतस्य विषये भाष्यकारः प्रतिपादयति उक्तं वा अत्रापि विचारः पूर्वं कृतः वर्तते किमुक्तम् असामर्थ्यात् नात्र नय आमन्तेन सामर्थ्यं केन तर्हि लिडन्तेन लिडन्तेन। अत्र वस्तुतः नयः सम्बन्धः अत्र हार्याञ्चकार इत्यत्र हारयाम् इत्यनेन नास्ति अपि तु चकार इत्यनेन वर्तते। फलतः अत्र न इत्यस्य सामर्थ्यं चकार इत्यनेन पदेन सह वर्तते न तु हारयाम् इत्यनेन सह। सामर्थ्याभावात् समासाभावः इति विचारितं वर्तते।
अतएव अत्र उक्तम किमुक्तम उक्तम वा किमुक्तम असामर्थ्यादिति नात्रन्नय आमन्तेन सामर्थ्यम केन तरहि लिडन्तेन वर्तते तेन सत्स्य स्वरूपमपि न चकार कारयाम न चकार कारयाम इति स्वरूपम अर्थात तत्र न इत्यस्य चकार इत्यनेन संबंधः न तु कार्यान् चकार इति कार्य कारयाम इत्यनेन एवं न जहार न जहार हार्यम तो हार्यान जहार तो अत्रापि तथैव वर्तते न जहार न चकार कार्यम हार्यान जहार अत्रापि तथा भवति इति अत्र अत्र प्रश्नः भवति अत्र जहार न जहार हारयाम इति यद् वर्तते तो अत्र कृञ्चानुप्रयुज्यते लिट् इति सूत्रेण क्री भू अस् एतेषामेव अनुप्रयोगः भवति अत्र ह्री इत्यस्य अनुप्रयोगः न भवति तर्हि न जहार हारयाम इति स्वरूपं भाष्ये कथं दत्तम् इत्यपि प्रश्नः अत्र वर्तते एतस्मिन् विषये अत्र कैयटेन न किमपि उक्तं किन्तु नागेशभट्ट अत्र प्रतिपादयति तत्र चकार इत्येतदर्थतः निबद्धं जहार इति वस्तुतः अत्र चकार इति स्वरूपं वर्तते हारयान् चकार किन्तु तस्य यः चकार इत्यस्य यः अर्थः तत्र भवति जहार इति तम अर्थम प्रदर्शयितुम अत्र जहार इति पदं दत्तं भगवता भाष्यकारेण वस्तुतः तत्र चकार इत्येव वर्तते किन्तु चकार इत्यस्य तस्य यः अर्थः तत्र समुत्पद्यते जहार इति यतो हि तत्र हार्यांचकार कार्यांचकार इत्यत्र क्रीधातु कश्चन भिन्न अर्थ न भवति सः यस्मात् धातोः सः सम्बद्धः भवति तेनैव धातुना तस्यैव धातुन् धातोः अर्थः तस्यापि भवति चकार इति कथनेन तत्र क्रीधातोः यः अर्थः स आगच्छेत् स न प्राप्नुयात् तत्र जहार इत्यर्थः एव तत्र प्राप्नुयात् इति कृत्वा जहार इत्यस्य अर्थस्य प्रदर्शनाय चकार इत्यस्य स्थाने जहार इति रूपं भगवता भाष्यकारेण दत्तं वस्तुतः हार्यान् चकार इत्यत्र चकार इव शब्दः वर्तते इति बोध्यम् इति नागेशः प्रतिपादितः एवं भूतः विचारः अतीव सम्यक् विचारः सुस्पष्ट विचारस्य भगवता भाष्यकारेण अत्र दत्तः वर्तते एतस्य सूत्रस्य अग्रे सूत्रं भवति अव्ययादाप्सुपः अव्ययात् उत्तरस्य आपः सुपश्च लुभवति इति सूत्रार्थः काशिकाग्रन्थे प्रदत्तः वर्तते अव्ययात् अर्थात् अव्ययसंज्ञकात् उत्तरस्य अर्थात् तस्मात् विहितः यः आप् यश्च ये च सुप्रत्ययाः तेषां समेषां लुभवति तत्र शालायां यत्र शालायां अत्र तत्र शालायां तत्र इति शब्दः यत्र इति शब्दः तो तत्र शब्दः अत्र यः वर्तते तदितश्चास्त्रविभक्ति इति सूत्रेण एतस्य अव्ययसंज्ञा भवति तत्र इत्यस्य यत्र इत्यस्य अव्ययसंज्ञायां जातायां किन्तु तत्र इति शब्दः यत्र इति शब्दः शालायाम् इत्यस्य विशेषणं वर्तते अतः यथा शालाशब्दः स्त्रीलिङ्गः तथैव तत्र इति शब्दोऽपि स्त्रीलिङ्गः भवति विशेषणत्वात् सर्वनामत्वात् तत्र टाप् इति भवति यतो स्त्रीत्ववक्षा वर्तते तथा टाप् प्रत्ययः तत्र आ इति स्वरूपं जायते यत्र आ इति स्वरूपं जायते तत्र अव्यादासुपः इति सूत्रेण तस्य लुग् जायते तेन तत्र शालायाम् अत्र यत्र शालायाम् इत्येव रूपं सिद्ध्यति
एवं सुपह विषय यदा कृत्वा हृत्वा इति रूपं वर्तते। अत्र क्री धातु ह्री धातु अत्र त्वा प्रत्ययः वर्तते। त्वा प्रत्ययान्तस्य कृत्वा इत्यस्य हृत्वा इत्यस्य तत्र अव्यय संज्ञा भवति। तदा तस्मात् विहितः यः सुप् प्रत्ययः तस्य लुग् भवति व्यादा सुपः इति सूत्रेण इत्थम् एतस्य व्याख्यानं काशिकाग्रन्थे विहितम्। भाष्यकारोऽपि एतस्मिन् विषये सम्यक् व्याख्यानम् एतस्य सूत्रस्य प्रस्तौति। तत्र तावत् पूर्वं वर्तते वार्तिकम्। किमस्ति वार्तिकम्? अत्र अव्यादाव सुपः अव्ययादापः लुग् वचनानर्थक्यं लिङ्गाभावात्। अर्थात् अव्ययात् यः आपः लुक् कथनं वर्तते तत् लुक् कथनम् अनर्थकमस्ति। यतो हि अव्ययसंज्ञकाः ये शब्दाः सन्ति तेषां न किमपि लिङ्गं भवति। सदृशं त्रिषु लिङ्गेषु सर्वासु च विभक्तिषु वचनेषु सर्वेषु यन्यवेति तदव्ययम्। अर्थात् तत्र संख्यापि नास्ति लिङ्गमपि नास्ति वचनमपि नास्ति। इति कृत्वा विभक्तिरपि काचन न भवति। अत एव उक्तं वर्तते सदृशं त्रिषु लिङ्गेषु सर्वासु च विभक्तिषु। विभक्तीनां यत् पार्थक्यं तदपि तत्र न प्रतीयते। एवं संख्यानां यत् स्वरूपं तदपि न प्रतीयते। अतः यदा तत्र स्त्रीत्वम् अस्त्येव नहि यदा किमपि लिङ्गं नास्ति तदा स्त्रीत्वमपि नास्ति तर्हि स्त्रीत्वविवक्षायां तत्र द्योतनाय यः टाप् प्रत्ययः डाप् प्रत्ययः चाप् प्रत्ययः कश्चनपि स्त्रीप्रत्ययः तस्य विधानमेव न स्यात्। यदा विधानमेव न स्यात् टाप् प्रत्ययस्य तर्हि तस्य लोपाय तस्य लुक् विधानार्थम् अव्यादाप् सुपः इति सूत्रेण अव्य तत्र कथं तत्र आप् इति ग्रहणस्य ग्रहणम् अत्र कृतं वर्तते इति प्रश्नः। अव्यादापः लुक् वचनम् अनर्थकं किं कारणं? लिङ्गाभावात् अलिङ्गम् अव्ययम्। अत्र कैयटः व्याख्याति न च स्त्री समानाधिकरण पक्षः स्त्रियाम् इत्यत्र आश्रितः। स्त्रियाम् इति सूत्रे स्त्री समानाधिकरणपक्षः कश्चन नाश्रितः। भूतम् इयं ब्राह्मणी इत्यादौ भूतादिभ्यः प्रत्ययप्रसङ्गात्। भूतम् इयं ब्राह्मणी इत्यत्रापि भूतादिभ्यः प्रत्ययतटावादिप्रत्ययः प्रसङ्गः स्यात्। एतदर्थम् अत्र स्त्री समानाधिकरणपक्षः स्त्रियाम् इत्यत्र नाश्रितः इति एवं रूपेण प्रश्नः कश्चन अत्र दत्तः वर्तते। अत्र एतस्य समाधानविषये तत्र नागेशभट्टः लिखति भूतम् इति सामान्य नपुंसकं। वस्तुतः अत्र भूता इयं ब्राह्मणी इति स्वरूपं भवेत् किन्तु भूतम् इत्यत्र तत्र ब्राह्मणित्यस्य विशेषणं तादृशं नास्ति। भूतमिति सामान्यतया उक्तं वर्तते सामान्यपुंसके नपुंसकत्वं वर्तते इति कथनस्य आशयः। एतस्मिन् विषये कश्चन आक्षेपः भवति किमिदं भवान् सुपः लुकं मृष्यति आपः लुकं न मृष्यति यथैव हि अलिङ्गम् अव्ययम् एवम् असङ्ख्यमपि। तात्पर्यं किम्? यथा अलिङ्गं मन्यते अव्ययं तथैव तत्र असङ्ख्यमपि वर्तते। यदा लिङ्गम् अलिङ्गमपि वर्तते असङ्ख्यमपि वर्तते तर्हि भवान् तत्र अव्ययपदात् सुपः लुकं स्वीकरोति आपः लुकं कथं न स्वीकरोति? किं कारणम् इत्यस्य? यदा अत्र असङ्ख्यं वर्तते तर्हि सुपः अपि विधानो न भवेत्। एतस्य समाधानविषये भाष्यकारः कथयति सत्यमेव सत्यमेवमेतत् अथवा भवतः कथनं सत्यं वर्तते। प्रत्ययलक्षणम् आचार्यः प्रार्थयमानः सुपः लुकं मृष्यति। प्रत्ययलुगे प्रत्ययलक्षणम् इति आचार्यः मन्यते तर्हि
प्रत्यय लक्षण आचार्य प्रत्यय लक्षण प्रार्थयमान सुपह लोकम दृश्यति सुपह लोकम स्वीकरोति आपः पुनः अस्य लोक इसति न किंचिदपि प्रयोजनम् अस्ति किंतु अत्र अव्ययात् विहितः यः आप तस्य लोक विषये किंचित् प्रयोजनम् नास्ति तर्हि कथम् अत्र आपहितस्य ग्रहणम् इति अत्र विचारः भवति पुनः अत्र विचारः अग्रे वर्तते उच्यमानेऽपि एतस्मिन् स्वादित्पत्रे न प्राप्नोति अर्थात प्रसक्ता दर्शनस्य लोपादि संज्ञा विधानात् उच्यमानेऽपि एतस्मिन् अत्र स्वादित्पत्रे न प्राप्नोति कथम न प्राप्नोति एकत्वादीनाम् अभावात् एकत्वादि संख्या भी तत्र नास्ति यदा एकत्वादिषु अर्थेषु स्वादयः विधीयन्ते जीवे के द्विवचन एक वचन बहुषु बहुवचनम इति सूत्राभ्याम एकवाक्यतां विधायैव एक वचने सु इति द्विवचने औ इति बहुवचने जसि प्रथमायाम एवमेव सर्वासु विभक्तिषु बोध्यम तो अत्र अत्र एकत्वादयः याः तत्र एकत्वादयः याः संख्याः ताः न सन्ति अव्ययेषु वचन तत्र एव वचनेश्वरेषु इत्युक्तं भवति एतस्मिन् विषये समाधानं वदति भाष्यकारः अविशेषेण उत्पद्यन्ते अविशेषेण सामान्येन उत्पद्यन्ते यतो हि नियमः भवति अविभक्तिं न प्रयुञ्जेत अपदं न प्रयुञ्जेत तत्र अपदस्य प्रयोगः लोकव्यवहारेण भवति पदस्य प्रयोगः भवति यदा अत्र विभक्तिर्न स्यात् पदसंज्ञैव न स्यात् तर्हि तत्पदम् अपदं स्यात् अतः लिखितं वर्तते अविशेषेण उत्पद्यन्ते सामान्येनैव तत्र भवन्ति इति तत्र उत्पन्नानां नियमः क्रियते प्राप्ताः सर्वे भवन्ति किन्तु यदा ते विधीयमानाः भवन्ति तदैव नियमः क्रियते अथवा प्रकृतान् अर्थान् अपेक्षनियमः क्रियते प्रकृतार्थ अर्थान् अपेक्ष विचार तत्र नियमः क्रियते के च प्रकृताः सन्ति प्रकृति प्राप्ताः अर्थाः के वर्तन्ते उच्यते एकत्वादयः एकत्वदित् बहुत् एषा एव संख्या सर्वत्र राजते तत्र स नियमः कः वर्तते एकस्मिन् एकवचनं न द्वयोः न बहुषु एकत्वेक्षायाम् एकवचनस्य विधानं भवति तत्र द्विवचनस्य बहुवचनस्य विधानं भवति एवं द्वयोरेव द्विवचनं द्वितीयवेक्षायां द्विवचनमेव भवति तत्र एकस्मिन् एकत्वविवक्षा न भवति बहुत्वविवक्षा न भवति बहुष्वेव बहुवचनं नैकस्मिन् न द्वयोः एवं बहुत्वस्य विवक्षायामेव बहुवचनस्य नियमनं भवति एकवचनस्य द्विवचनस्य वा नियमनं न भवति अतः अत्र सामान्येन तेषां कुत्र भवति तत्र नियमः भवति यत्र न काचनपि संख्या तत्रापि एकत्वसंख्या भवति एवं यत्र न किमपि लिङ्गं तत्र नपुंसकलिङ्गं भवति इत्युक्तं वर्तते अतः अत्र एकत्ववीक्षायाम् एकवचनस्य सुपः प्राप्तिर्भवति विधानं भवति तस्य लुग्विधानाय अव्यादा सुपः इति सूत्रं वर्तते इति समाधानं प्रथमं समाधानं भगवता भाष्यकारेण दत्तम् अग्रे उच्यते आचार्यप्रवृत्तिर्ज्ञाप्यति उत्पद्यन्ते अव्येभ्यः स्वादयः यदयम् अव्यादा सुपः इति लुकं शास्ति प्राप्तौ सत्यां निषेधः प्राप्तौ सत्यां लुक् यदा प्राप्तिर्भवति तदैव लुक् स्यात् यदा प्राप्तिरेव नास्ति कस्य लुक् भवेत् अतः अव्ययादासुपः इति सूत्रेण अव्ययात् विहितस्य आपः सुपश्च लुग् भवति यत् उक्तं सूत्रकारेण अनेन ज्ञायते यत् अवेभ्यः सुबुत्पत्तिर्भवति आचार्य अथवा आचार्यप्रवृत्तिर्ज्ञापयति उत्पद्यन्ते अव्ययेभ्यः स्वादयः यदयं व्यादासुपः इति मुखं शास्ति एवम् अत्र सूत्रकरणसामर्थ्यात् अत्र अव्यय शब्देभ्यः विभक्ति विधानं भवति
तेषां लुक विधानार्थम अव्यवदासुपा इति सूत्रं प्रवर्तते तेन लुक सति अत्र एतत् कार्यं भवति अर्थात् अव्यवदासुपा इति यत् सूत्रं वर्तते सार्थकं वर्तते तत्र शालायां यत्र शालायां इत्यत्र आपः लुक् भवति एवमेव अत्र यथा अत्र उक्तं वर्तते एकत्वस्य संख्यायाः एकत्वसंख्या सर्वत्र सत्वात् तत्र सूत्पत्ति भवितुम् अर्हति एवमेव अत्र समाधानम् अत्र भगवता भाष्यकारेण दत्तं वयमत्रैव विरमामः पुनः अग्रे तत्र श्वः एतस्मिन् विषये विचारः भविष्यति सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।